ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 6 श्लोका 5। निःशेष विश्व निःशेष विश्व निःशेष विश्व रचनाच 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 निःशेष विश्व रचनाच निःशेष विश्व रचनाच निःशेष विश्व रचनाच कटाक्ष मोक्षः कटाक्ष मोक्षः कटाक्ष मोक्षः निःशेष विश्व रचनाच कटाक्ष मोक्षः निःशेष विश्व रचनाच कटाक्ष मोक्षः निःशेष विश्व रचनाच कटाक्ष मोक्षः कर्णौ दिशः कर्णौ दिशः कर्णौ दिशः अश्वियुगलम् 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 कर्णौ दिशोश्वियुगलम् कर्णौ दिशोश्वियुगलम् कर्णौ दिशोश्वियुगलम् तव नासिके द्वे तव नासिके द्वे तव नासिके द्वे कर्णौ दिशोश्वियुगलम् तव नासिके द्वे कर्णौ दिशोश्वियुगलम् तव नासिके द्वे कर्णौ दिशोश्वियुगलम् तव नासिके द्वे निःशेष विश्व रचनाच कटाक्ष मोक्षः निःशेष विश्व रचनाच कटाक्ष मोक्षः निःशेष विश्व रचनाच कटाक्ष मोक्षः कर्णौ दिशोश्वियुगलम् तव नासिके द्वे कर्णौ दिशोश्वियुगलम् तव नासिके द्वे कर्णौ दिशोश्वियुगलम् तव नासिके द्वे निःशेष विश्व रचनाच कटाक्ष मोक्षः कर्णौ दिशोश्वियुगलम् तव नासिके द्वे निःशेष विश्व रचनाच कटाक्ष मोक्षः कर्णौ दिशोश्वियुगलम् तव नासिके द्वे निःशेष विश्व रचनाच कटाक्ष मोक्षः कर्णौ दिशोश्वियुगलम् तव नासिके द्वे लोभत्रपे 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 च च च लोभत्रपे च लोभत्रपे च लोभत्रपे च भगवन् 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 लोभत्रपे च भगवन् लोभत्रपे च भगवन् लोभत्रपे च भगवन् अधर उत्तर ओष्ठौ अधर उत्तर ओष्ठौ अधर उत्तर ओष्ठौ अधरोक्तरोष्ठौ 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 लोभत्रपे च भगवन् लोभत्रपे च भगवन् लोभत्रपे च भगवन् अधरोक्तरोष्ठौ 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 लोभत्रपे च भगवन् अधरोक्तरोष्ठौ लोभत्रपे च भगवन् अधरोक्तरोष्ठौ लोभत्रपे च भगवन् अधरोक्तरोष्ठौ तारागणाः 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 च च च तारागणाश्च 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 दशनाः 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 तारागणाश्च दशनाः तारागणाश्च दशनाः तारागणाश्च दशनाः शमनः च दंष्ट्रा शमनः च दंष्ट्रा शमनः च दंष्ट्रा शमनश्च दंष्ट्रा
शमनश्च दंष्ट्रा शमनश्च दंष्ट्रा तारागणाश्च दशनाः तारागणाश्च दशनाः तारागणाश्च दशनाः शमनश्च दंष्ट्रा शमनश्च दंष्ट्रा शमनश्च दंष्ट्रा तारागणाश्च दशनाः शमनश्च दंष्ट्रा तारागणाश्च दशनाः शमनश्च दंष्ट्रा तारागणाश्च दशनाः शमनश्च दंष्ट्रा लोभत्रपे च भगवन् अधरोत्तरोष्ठौ लोभत्रपे च भगवन् अधरोत्तरोष्ठौ लोभत्रपे च भगवन् अधरोत्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा तारागणाश्च दशनाः शमनश्च दंष्ट्रा तारागणाश्च दशनाः शमनश्च दंष्ट्रा निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् अधरोक्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा लोभत्रपे च भगवन् अधरोक्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा लोभत्रपे च भगवन् अधरोक्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् अधरोक्तरोष्ठौ तारागणाश्च दशना शमनश्च दंष्ट्रा निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् अधरोक्तरोष्ठौ तारागणाश्च दशना शमनश्च दंष्ट्रा निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् अधरोक्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोक्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोक्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोक्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा